स्वस्तिवाचन के लिए हाथ में अक्षत, फूल, जल ले लें और हाथ जोड़ें और मेरे साथ सुने। ओम ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ऋषदश्वमरुतः कृष्णमादरः शुभं यावानो विदधेषु यज्ञयग्निजिन्मः मानवः सुरक्षसो विश्वनो देवा औषाग्मनिः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्यमाक्षभिर्जयत्राः स्तरेरङ्गैस्तुष्टुवासस्तानुभिर्वयसेमहि देवहितं यदायु सन्तमिन्नु सर्दो अन्तिदेवा यत्राः न चक्राजरसं तनु नाम पुत्राशो यत्र पित्रो भवन्ति मानुमध्यारिसतायुर्गन्तौ आदितिद्योरदितिरन्तरिक्षमादितिर्माता च पिता च पुत्रो विश्वदेव अदिति पञ्चदिति जनित्वन्दो। ॐ शान्तिरन्तरिक्ष शान्तिराप शान्तिः रुद्र शान्ति वनस्पत शान्ति ब्रह्म शान्तिः गंगा शान्ति सर्वशान्तिरेव शान्ति श्यामा शान्तिरेरि। ॐ शान्तिरेव शान्ति। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। ग्राम देवताभ्यो नमः। कुलदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। ॐ गणानं त्वा गणपति गुंहवामहे प्रियणं त्वा प्रियपति गुंहवामहे निधिनं त्वा निधिपति गुंहवामहे पशुमं जानी गर्मधमा त्वं जासि गर्मधाम। प्रणाम।